ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಹರಿ ಓಂ. ಪ್ರದೇಮಹೇ ವಿದಥೇ ಶಗಂಸಿ ಶಗುಂ ಹರಿ ಯರ್ಪ್ರಿಯಃ ಪ್ರತೇವನ್ವೇ. Which ones are these? 101. ವನುಷೋ ಹರ್ಯತಂ ಮದಂ ಇಂದ್ರೋ ನಾಮ ಘೃತನ್ನಯಃ ಹರಿಭಿಶ್ಚಾರುಸೇಚತೆ ಶ್ರುತೋ ಗಣ ಆತ್ವಾ ವಿಶಂತು ಹರಿವರ್ಪಸಂಗಿರಃ ಇಂದ್ರಾಧಿಪತೇಧಿಪತಿಸ್ತ್ವಂ ದೇವಾನಾಮಸಿ. Pa is down, right? Yeah. Once more. Adhipatim mam ಆಯುಷ್ಮಂತಂ ವರ್ಚಸ್ವಂತಂ ಮನುಷ್ಯೇಷು ಕುರು. ಇಂದ್ರಶ್ಚ ಸಮ್ರಾಟ್ ವರುಣಶ್ಚ ರಾಜ ತೌ ತೇ ಭಕ್ಷಂ ಚಕ್ರತುರಗ್ರ ಏತಂ. ತಯೋರನುಭಕ್ಷಂ ಭಕ್ಷಯಾಮಿ ವಾಗ್ಜುಷಾಣ ಸೋಮಸ್ಯ ತೃಪ್ಯತು. ಪ್ರಜಾಪತಿರ್ವಿಶ್ವಕರ್ಮ ತಸ್ಯ ಮನೋ ದೇವೈ ಯಜ್ಞೇನ ರಾಧ್ಯಾಸಂ. ತಸ್ಯ ಮನೋ ದೇವೈ ಯಜ್ಞೇನ ರಾಧ್ಯಾಸಂ. ಅರ್ಥೇಗಾ ಅಸ್ಯ ಜಹಿತಃ ಅವಸಾನಪತೆ ವಸಾನಂ ಮೇ ವಿಂದ. ನಮೋ ರುದ್ರಾಯ ವಾಸ್ತೋಷ್ಪತಯೇ ಆಯನೆ ವಿತ್ರವಣೆ ಉದ್ಯಾನೆ ಯತ್ಪರಾಯಣೆ ಆವರ್ತನೆ ವಿವರ್ತನೆ ಯೋಗೋಪಾಯತಿ ತಗುಂಹುಬೆ ಯಾನ್ಯಪಾಮಿತ್ಯಾನ್ಯಪ್ರತೀಪ್ತಾನ್ಯಸ್ಮಿ ಯಮಸ್ಯ ಬಲಿನಾಚರಾಮಿ. ಇಹೈವ ಸಂತಃ ಪ್ರತಿತದ್ಯಾತಯಾಮಃ ಜೀವಾಜೀವೇಭ್ಯೋ ನಿಹರಾಮ ಏನತ್. ನೃಣಾ ಅಸ್ಮಿನ್ ನೃಣಾಃ ಪರಸ್ಮಿನ್ ತೃತೀಯೇ ಲೋಕೆ ಅನೃಣಾ ಸ್ಯಾಮ. ಯೇ ದೇವಯಾನಾ ಉತ ಪಿತೃಯಾಣಾ ಆಹ ಸರ್ವಾನ್ ಪಥೋ ಅನೃಣಾ ಆಕ್ಷೀಯೇಮ. ಇದಮೋನು ಶ್ರೇಯೋ ವಸಾನಮಾಗನ್ಮ. ಶಿವೇನೋ ದ್ಯಾವಾ ಪೃಥಿವೀ ಉಭೇ ಇಮೇ.
गोमद्धनवदश्ववदूर्जस्वत् सुवीरा वीरैरनुसञ्चरेम अर्कः पवित्रगं रजसो विमानः पुनाति देवानां भुवनानि विश्वा द्यावा पृथिवी पयसा संविधाने घृतं दुहाते अमृतं प्रपीने पवित्रमर्को रजसो विमानः पुनाति देवानां भुवनानि विश्वा सुवर्ज्योतिर्यशो महत् अशीमहि गाधमुत प्रतिष्ठाम् चातयत श्रीणीतागं सत्यमाहुरश्रीमहि गणे कुरु विद्रवणे पितृयाणा अर्को रजसो विमानस्त्रीणि च उदस्तां सीत् सविता मित्रो अर्यमा सर्वानमित्रानवधीद्युगेन बृहन्तं मामकरद्वीरवन्तम् रथन्तरे श्रेयस्व स्वाहा पृथिव्याम् वामदेव्ये श्रेयस्व स्वाहा अन्तरिक्षे बृहते श्रेयस्व स्वाहा दिवि बृहता त्वोपस्तभ्नोमि आत्वा ददे यशसे वीर्याय च अस्मास्वग्निया योजन् दधाथेन्द्रियं पयः यस्ते द्रप्सो यस्त उदर्षः दैव्यः केतुर्विश्वं भुवनमाविवेश स नः पाह्यरिष्ट्यै स्वाहा अनुमा सर्वो यज्ञो यमेतु विश्वे देवा मरुतः सामार्कः आप्रियश्छन्दागंसि निविदो यजोगंषि अस्यै पृथिव्यै यद्यज्ञियम् प्रजापतेर्वर्तनिमनुवर्तस्व प्रजापतेर्वर्तनिमनुवर्तस्व प्रजापतेर्वर्तनिमनुवर्तस्व
अनुवीरैरनुराध्यामगोभिः अन्वश्वैरनुसर्वैरुपुष्टैः अनुप्रजयान्विन्द्रियेण देवानो यज्ञमृज्युधानयन्तु प्रतिक्षत्रे प्रतिष्ठामि राष्ट्रे प्रत्यश्वेषु प्रतिष्ठामि गोषु प्रतिप्रजायां प्रतिष्ठामि भव्ये विश्वमन्याभिवावृधे तदन्यस्यामधिश्रितम् दिवे च विश्वकर्मणे पृथिव्यै चाकरन् नमः अस्कान्द्यौ पृथिवीम् अस्कान् ऋषभो युवागाः स्कन्नेमा विश्वाभुवना स्कन्नो यज्ञः प्रजनयतु अस्कानजनिप्राजनी आस्कन्ना जायते वृषा स्कन्नात् प्रजनिषीमहि ये देवा येषामिदं भागधेयं बभूव येषां प्रयाजा उतानुयाजाः इन्द्रज्येष्ठेभ्यो वरुणराजभ्यः अग्निहोत्रभ्यो देवेभ्यः स्वाहा उतत्यानो दिवामतिः अदितिरूत्यागमत् सा शन्ताचीमयस्करत् अपस्त्रिधः उतत्यादैव्याभिषजा शन्नस्करतो अश्विना यूयातामस्मद्रपः अपस्त्रिधः शमग्निरग्निभिस्करत् शन्नस्तपतु सूर्यः संवातो वात्वरपाः अपस्त्रिधः तदित्पदन्न विचिकेत विद्वान् यन्मृतः पुनरप्येति जीवान् त्रिवृद्यद्भुवनस्य रथवृत् जीवो गर्भो न मृतः स जीवात् प्रत्यस्मै पिपीषते विश्वानि विदुषे भर अरङ्गमाय जग्मवे अपश्चाद्दघ्वने नरे इन्दुरिन्दुमभागात्
इंदोरिन्द्रोपात् तस्य त इन्दविन्द्रपीतस्य मधुमतः once more उपहूतस्योपहूतो भक्षयामि उदर्श इन्द्रियेण गामतिररप अगात्रीणि च ब्रह्म प्रतिष्ठा मनसो ब्रह्मवाचः ब्रह्मयज्ञानागं हविषामाज्यस्य अतिरिक्तं कर्मणो यच्च हीनम् यज्ञः पर्वाणि प्रतिरन्नेति कल्पयन् स्वाहा कृताहुतिरेतु देवान् आश्रावितमत्याश्रावितम् वषट्कृतमत्यनोक्तं च यज्ञे अतिरिक्तं कर्मणो यच्च हीनम् यज्ञः पर्वाणि प्रतिरन्नेति कल्पयन् स्वाहा कृताहुतिरेतु देवान् यद्वो देवा अधिपादयानि वाचा चित्प्रयतं देवहेडनम् अरायो अस्माकम् अभिदुच्छुनायते अन्यत्रास्मन्मरुतस्तन्निधेतन ततम् आपस्तदुतायते पुनः स्वाधिष्ठाधीतिरुचथा यशस्यते अयगं समुद्रौत विश्वभेषजः स्वाहा कृतस्य समुतृप्नुतर्भुवः उद्वयं तमसस्परी उदुत्यं चित्रम् इमं मे वरुण तत्त्वायामि त्वन्नो अग्ने सत्वन्नो अग्ने स्वमग्ने अयासि प्रजापते इमं जीवेभ्यः परिधिं दधामि महिषान्नुगादपरो अर्धमेतम् शतं जीवन्तु शरदः पुरूचीः तिरो मृत्युं दधतां पर्वतेन इष्टेभ्यः स्वाहा वषडनिष्टेभ्यः स्वाहा भेषजन्दुरिष्ट्यै स्वाहा निष्कृत्यै स्वाहा दौरा आर्ध्यै स्वाहा दैवीभ्यस्तनूभ्यः स्वाहा
स्वाहा दैवीभ्यस्तनोभ्य स्वाहा रद्ध्यै स्वाहा समृद्ध्यै स्वाहा रथ्यै स्वाहा समृद्ध्यै स्वाहा रथ्यै स्वाहा समृद्ध्यै स्वाहा यत इन्द्रभयामहे G, can I tell this? या यत इन्द्रभयामहे ततो नो अभयं प्रति अधर्मं छाब्दितवदन्न ऊतये विद्विषो विमृधोषहि स्वस्तिदा विशस्पतिः रच्चः विमृधोषि क्षेन्द्रः पुरये पुनः स्वस्तिदा अभयं करः आभिर्गेभिर्यततो न ऊनम् आप्याये हरिवो वर्धमानः यदा स्तोत्रभ्यो महि गोत्रार्जासि भूयिष्ठभाजो अधते स्याम अना आज्ञातं यदा ज्ञातम् अनाज्ञातं यदा ज्ञातं अनाज्ञातं यदा ज्ञातं यज्ञस्य क्रियते मिथो यज्ञस्य क्रियते मिथो यज्ञस्य क्रियते मिथो अग्ने तदस्य कल्पया अग्ने तदस्य कल्पया अग्ने तदस्य कल्पया त्वगं हि वेत्थ यथा तथम् तगुं हि वेत्थ यथा तथं तगुं हि वेत्थ यथा तथं पुरुषसंमितो यज्ञः पुरुषसंमितो यज्ञः पुरुषसंमितो यज्ञः यज्ञः पुरुषसंमितः यज्ञः पुरुषसंमितः यज्ञः पुरुषसंमितः अग्ने तदस्य कल्पया अग्ने तदस्य कल्पया अग्ने तदस्य कल्पया त्वगं हि वेत्थ यथा तथम् तगुं हि वेत्थ यथा तथं त्वगुं हि वेत्थ यथा तथं यत्पाकत्रा मनसा दीनदक्षाना यज्ञस्य मन्वते मर्तासः अग्निष्टद्धोता आक्रतुविद्विजानन् यजिष्ठो देवागमृतुषो यजाति देवागश्चित्रं तनोभ्यस्वाहोनं पुरुषसंहितोऽग्ने तदस्य कल्पय पञ्च च यद्देवादेवहेडनम् या यद्देवादेवहेडनं देवासश्च प्रभावयम् आदित्यास्तस्मान् मामुञ्चिता तस्य तेनामुदा देवाजीवनकाम्यायत वाचामृतमोदिमा अब्दुर्वातस्मादेन सह गार्हवत्यस्मुञ्चतु ऋतायानि च कृमा करोतु वामनेन सम् ऋतेन द्यावा पृथिवी ऋतेन द्यावा पृथिवी ऋतेन द्यावा पृथिवी ऋतेन त्वगं सरस्वती ऋतेन त्वगुं सरस्वती ऋतेन त्वगुं सरस्वती ऋतान् मामुञ्चतागं हसः ऋतान् मामुञ्चतागुं हसः ऋतान् मामुञ्चतागुं हसः यदन्यकृतमारिमा G, can I tell this? या यदन्यकृतमारिमा सजातशकुं सात् उतवाजामिशकुं सात् जायसशकुं सात् उतवाकनीयसः अनाज्ञातं देवसंज्ञतेनः तस्मात् त्वमस्मान् जातवेदो मुग्धे यद्वाचा यन्मनसा आहुभ्यां पुरभ्यामष्ठीवद्भ्यां शेषणैर्यदनतं च कृमा वयम् ओके हरिः ओम् हरिः ॐ